श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं लब्धैश्वर्यसमुन्नध्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 3 अध्यायं 7 तत्त्वनिरूपणम्। ओं नमः चण्डिकायै। ब्रह्म उवाच एवं प्रभावासा देवी मया दृष्टात विष्णुना शिवेनापि महाभाग तास्ता देव्य पृथक् पृथक्। व्यास उवाच इत्याकर्ण्यपितुर्वाक्यं नारदो मुनिसत्तमः पप्रच्छ परमप्रीतः प्रजापतिमिदं वचः। नारद उवाच पुमानाद्यो विनाशीयो निर्गुणोच्युतिरव्ययः दृष्टश्चैवानुभूतश्च तद्वदस्व पितामह। त्रिगुणावीक्षिता शक्तिः निर्गुणा कीदृशी पितः तस्या स्वरूपं मे ब्रूहि पुरुषस्य च पद्मजः। यदर्थं च मया तप्तं स्वेदद्वीपे महातपः दृष्टा सिद्धा महात्मानः तापसा गतमन्यवः। परमात्मा न सम्प्राप्तो मयासौ दृष्टिगोचरः पुनः पुनस्तपस्वी तीव्रं कृतं तत्र प्रजापते भवता सगुणा शक्तिः दृष्टा तात मनोरमा निर्गुणां निर्गुणश्चैव कीदृशौ तौ वतस्व मे। व्यासोवाच इति पृष्टपिता तेन नारदेन प्रजापतिः उवाच वचनं तथ्यं मिथः पूर्वं पितामहः। ब्रह्म उवाच निर्गुणस्य मुने रूपं न भवेत् दृष्टिगोचरं दृश्यच्च नश्वरं यस्माद् अरूपं दृश्यते कथं निर्गुणा दुर्गमा शक्तिः निर्गुणश्च तथा पुमान् ज्ञानगम्यौ मुनीनां तु भावनीयौ तथा पुनः अनादिनिधनौ विद्धि सदा प्रकृतिपुरुषौ विश्वासेनापि गम्यौ तौ न विश्वासेन कर्हिचित् चैतन्यं सर्वभूतेषु युद्धद्वित्ति परात्मकं तेजः सर्वत्रकं नित्यं नानाभावेषु नारद ताञ्च महाभागव्यापकौ विद्धि सर्वकौ ताभ्यां विहीनां संसारे न किं। या शक्ति परमासौ योऽसौ सा परमा मथा अन्तरं नैतयो गोपी सूक्ष्मं वेद च नारद अतीत्यत् सर्वशास्त्राणि वेदान् साङ्गाश्च नारद न जानाति तयो सूक्ष्मम् अन्तरं विरतिं विना अहङ्कारकृतं सर्वं विश्वं स्थावर जङ्गमं कथं दद्रहितं पुत्र भवेत् कल्पशतैरपि निर्गुणं सगुणपुत्र कथं पश्यति चक्षुषा सगुणं च महाबुद्धे चेतसा संविचारय पित्तेनाच्छादिता जिह्वा चक्षुश्च मुनिसत्तमा कडुपित्तं विजानाति रसं रूपं न दत्ता गुणैः समा यावन्न गुणविच्छेदः तावत् तद्दर्शनं कुतः तं पश्यति तदा चित्ते यदाहङ्कारवर्जितः। नारदो उवाच स्वरूपं देवदेवेश त्रयाणामेव वितरात् गुणानां यत् स्वरूपोऽस्ति ह्यङ्कारस्ति त्रिरूपकः सात्विको राजसश्चैव तामसश्च तथा परः विभेदेन स्वरूपाणि वदस्व पुरुषोत्तम यज्ञात्वा विप्रमुच्येऽहं ज्ञानं तत्त्वद मे प्रभो गुणानां लक्षणान्येव विततानि विपाकशः। ब्रह्म उवाच त्रयाणां शक्तयस्त्रिस्तद्विप्रवीमि तवानघ ज्ञानशक्तिक्रियाशक्तिरर्थ तेषां कार्याणि वक्ष्यामि शृणु नारद तत्त्वतः। तामस्या द्रव्यशक्तेश्च शब्दस्पर्शसमुद्भवः रूपं रसश्च गन्धश्च तन्मात्राणि प्रचक्षते शब्दैकगुणमाकाशं वायुस्पर्शगुणस्तथा स्वरूपैकगुणोऽग्निश्च जलं रसगुणात्मकं पृथ्वी गन्धगुणाज्ञेया सूक्ष्माण्येतानि नारद
सप्तशैतानि मिलित्वा तु द्रव्यशक्तियुतानि वै तामसाहङ्कारजगः स्यात्सर्गस्तदनुवृत्तिकः राजस्याच्च क्रियाशक्तेरुत्पन्नानि शृणुष्व मे श्रोत्रं त्वग्रसनाचक्षुः घ्राणं चैवै साधनानि किलैतानि क्रियाशक्तिमयानि च उपादानां किलैतेषां चिदनुवृत्तिरुच्यते ज्ञानशक्तिसमायुक्ताः सात्विकाश्च समुद्भवाः दिशो वायुश्च सूर्यश्च वरुणश्च शिवानावपि ज्ञानेन्द्रियाणां पञ्चानां पञ्चाधिष्ठातृदेवताः चन्द्रो ब्रह्मा तथा रुद्रः क्षेत्रज्ञश्च चतुर्थकः इत्यन्तःकरणाख्यस्य बुद्ध्यादेश चादिदैवतं चत्वार्येव तथा प्रोक्ताः किलाधिष्ठातृदेवताः मनसा सह चैतानि नूनं पञ्चदशैव तु सात्विकस्य तु सर्गोऽयं सात्विकाख्यप्रकीर्ति साधकस्य तु ध्यानादौ स्थूलरूपं प्रचक्षते शरीरं सूक्ष्ममेवेदं पुरुषस्य प्रकीर्तितं मम चैव शरीरं वै सूत्रमित्यभिधीयते स्थूलं शरीरं वक्ष्यामि ब्रह्मणः परमात्मनः शृणु नारद यत्नेन यत् श्रुत्वा विप्रमुच्यते तन्मात्राणि प्रोक्तानि भूतसूक्ष्माणि यानि वै पञ्चीकृत्य तु तान्येव पञ्चभूतसमुद्भवः पञ्चीकरणभेदोऽयं शृणु संवदत किल प्रथमं रसतन्मात्रामुपादाय मनस्यपि कल्पयेच्च तथा तद्वै यथा भवति शोधकं शिष्टानां चैव भूतानाम् अंशान् कृत्वा पृथक् पृथक् तथा भूतविभागे चैतन्ये च प्रकाशिते चैतन्यस्य प्रवेशात् तदाहमिति संशयः प्रतीयमाने तेनैव विशेषणाभिमानतः आदिनारायणो देवो भगवान् सोच्यते घनीभूतेत भूतानां विभागे स्पष्टतां गते वृद्धिं प्राप्य गुणैश्चेत्थम् एकैकगुणवृत्तितः आकाशश्च गुणश्चैक शब्द एव चापरः शब्दस्पर्शो च वायोश्च द्वौ गुणौ परिकीर्तितौ अग्ने शब्दश्च स्पर्शश्च रूपमेते त्रयो गुणाः शब्दस्पर्शरूपरसाश्च चत्वारो वै जलस्य च स्पर्श शब्दरसारूप सर्वे जीवा मिलित्वैव ब्रह्माण्डं स समुद्भवाः चतुरशीतिलक्षाश्च प्रोक्ता वै जीवजातयः इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसहस्र्यां संहितायां तृतीयस्कन्धे तत्त्वनिरूपणवर्णनं नाम सप्तमोऽध्यायः। ओं श्रीजगदम्बार्पणमस्तु।